यथा देहपातेपि कीर्तिः स्थिरा स्यात् तथा हे मनः सर्वथा वर्तितव्यम् परार्थे स्वदेहं नियुज्य त्वयात्र यथा चन्दनं सज्जनास्तोषणीयः कीर्ति कामिनः सदाचारिणः प्रिय दर्शकाः वार्तावल्याः अभिनवम् अंकमादाय उपस्थितोऽस्मि अहं सुनील जोशी स्वीकुर्वन्तु ममाभिवादनम् प्रिय दर्शकाः वार्तावली प्रस्तुतये सुनीलेन सह उपस्थिता अहं ऋचा प्रणमामि सर्वान् ऋचे सदाचरणाय सर्वथा कस्यचिदपि जनस्य मनः एव मूलतः प्रबोधनीयम् उत्तमास्ति इयमुक्तिः मनसः नियमनेन च असौ देशकालौ सुविचार्य विवेकेन व्यवहरति ईदृशश्चैव प्रयत्नः पूर्णतः सफलीभवति यथा च उच्यते देशकालौ समासाद्य विक्रमेत विचक्षणः देशकाल व्यतीतो हि विक्रमो निष्फलो भवे बुद्धिमान व्यक्ति को चाहिए कि वो देशकाल के अनुकूल प्रयत्न करें। देशकाल के प्रतिकूल किया गया प्रयत्न विफल हो जाता है। The wise should make their efforts in accordance with the situation. Efforts not in tune with the situation prove to be futile. प्रिय दर्शकाः देशकालौ चैव समासाद्य इदानीम् अग्रे सरामः वयं सद्यः कालिक घटनाक्रमान् प्रति साम्प्रतिकश्च कालः राजनीतिक सक्रियतामयः प्रवर्तते अतश्चैव वार्ता जगत्यपि तस्य प्रभावः परिलक्ष्यते होलिकोत्सवस्य पूर्वसन्ध्यायां प्रधानमन्त्रिणा नरेन्द्रमोदिना ध्वन्यङ्कनमाध्यमेन साधितः राष्ट्रस्य 25 लक्ष प्रहरिभिः सह संवादः उक्तं च यत् प्रहरी किल निष्ठायाः पर्यायी शब्दः प्रधानमन्त्रिणं नरेन्द्रमोदिनं भाजपाध्यक्षम् अमितशाहं च समेत्य भाजपादलीयैः सकलनेतृभिः स्वकीय ट्विटर् सङ्केतेषु स्वनाम पूर्वं प्रहरिशब्दः योजितः कांग्रेस्दलमधिक्षिप्य भाजपादलेनोक्तं यत् देशस्य एकैकोऽपि जनः वदति अहं प्रहरी इति न्यायमूर्तिः पिनाकी चन्द्रघोषः अरेशस्य प्रथमलोकपालत्वेन प्रतिश्रुतवान् राष्ट्रपतिना रामनाथकोविन्देन असौ पदगोपनीयतार्थं प्रतिज्ञापितः गोवा मुख्यमंत्री देशस्य च प्राक्तनः रक्षामंत्री मनोहर पर्रिकरः प्रदीर्घ रुग्णतानन्तरं पणजी नगरे पञ्चत्वं उपगतः राष्ट्रपति उपराष्ट्रपति प्रधानमंत्री समेतैः समस्त राजनीतिक दलानां नेतृभिः मनोहर पर्रिकर निधनम् आलक्ष्य शोकः प्रकटितः प्रमोद सावन्तः गोवा मुख्यमन्त्रित्वेन प्रतिश्रुतवान् राज्यपाल मृदुला सिन्हावर्यया राजभवने सम्पन्न समारोहे मुख्यमन्त्री अन्ये च एकादश मन्त्रिणः पदगोपनीयतार्थं प्रतिज्ञापिताः मालदीव यात्रारता विदेशमन्त्री सुषमा स्वराजः पारस्परिक सहयोग विषयकान् विविध विषयान् अधिकृत्य तत्रत्य राष्ट्रपतिना मोहम्मद सोली वर्येण सह मन्त्रितवती विगतवर्षे नवम्बर मासे इब्राहिम मोहम्मद सोली सर्वकारद्वारा शासनाधिगमात् अनन्तरं भारतपक्षतः इयम् आद्या समग्र द्विपक्षीय मन्त्रणा अस्ति पाकिस्तानाय अमेरिकीयं प्रबल प्रतिबोधनं भारतं पुनराक्रम्यते चेत् पाकिस्तान कृते महासङ्कटम् उद्भविष्यति पीएनबी प्रवञ्चनाकाण्डे पलायितः आरोपी नीरव मोदी लंदन नगरे निगडितः अनतिचिरमेव लंदनस्थेन वेस्टमिन्स्टर न्यायालयेन निग्रहणादेशः प्रसारितः आसीत् विशिष्टः वैश्विक ओलिम्पिक क्रीडा महोत्सवः अबुधाबी नगरे सम्पन्नः क्रीडा महोत्सवेऽस्मिन् भारतस्य प्रदर्शनमासीत् भव्यम् भारतेन 85 सौवर्णैः सह साकल्येन 68+300 पदकानि विजितानि भारत नेपालयोर्मध्ये एक समान निधिः इति विषयम् अवलम्ब्य नेपाल राजधान्यां काठमाण्डू नगरे अचिरमेव अन्ताराष्ट्रिय विचारगोष्ठी एका समायोजिता नेपालस्थ भारतीय दूतावासेन संस्कृति मन्त्रालयेन च नेपाले आयोजितः एकमासात्मकः भारतोत्सवः यस्य उपसंहारानुषङ्गेण संगोष्ठीयं समायोजिता ऋचे श्रीमद्भगवद्गीतायां भगवता श्रीकृष्णेन प्रतिपादितं तत्त्वचिन्तनम् आधुनिके युगेऽपि अनुकरणीयमस्ति सत्यमुक्तं कतिपयाश्च जनाः अस्मान् परितः एव गीतोक्तं कर्मयोगम् आचरन्तः सन्दृश्यन्ते प्रियदर्शकाः अनतिचिरमेव पञ्चत्वे निलीनः प्राक्तनः केन्द्रीयो मन्त्री गोवाराज्यस्य च मुख्यमन्त्री मनोहर पर्रिकरः आसीद् अस्य स्पष्टप्रमाणम्
तदीयं च जीवनं सकलानां कृते आदर्शभूतम् इति मन्येऽहम्। प्रस्तूयते अत्र यशो जीविनं मनोहर परिकरं प्रति वार्तावली पक्षता श्रद्धा सुमनाञ्जलिः। जीवन्ति तु समे एव, तथापि केचन जनास्तावत् स्वजीवित्वेन आदर्शम् उपस्थापयन्ति, यथा च नाम ते मृत्युम् आलिङ्गयन्ति। तत्कृतित्वं तु भाविप्रजाभ्यः सर्वथा अनुकरणीयमेव सिध्यति। मनोहर परिकरोऽपि नूनम् ईदृशमेव आसीत्, अनुपमं व्यक्तिमत्त्वम्। विगतैकवर्षात् प्रभृति पेन्क्रियास् इति अग्न्याशयस्य दुर्धरकर्करोगेण संत्रस्तेन तेन यादृग्जिजीविषया मृत्युना सह सङ्घर्षपुरस्सरम् अन्तिमश्वासपर्यन्तं स्वदायित्वम् अनुष्ठितं। तदालक्ष्य निःशेषमपि विश्वं तत्पुरतो नतमस्तकमभूत्। मनोहर पर्रिकरः आसीत् भारतीयराजनीतेः तारङ्गणे सर्वाधिकप्रभासितनक्षत्ररूपः। निरतिशयसामर्थ्यसम्पन्ने सत्यपि तदीया प्रामाणिकता, तदीया च आडम्बरशून्या जीवनशैली अवर्तत अनन्यसाधारणी। रक्षामन्त्रित्वमतिरिच्य तेन चतुर्वारं गोवाराज्ये मुख्यमन्त्रिपदभारो निर्व्यूढः। तस्य जीवनचर्या तु तदापि सामान्यजनसदृशी एव आसीत्। पुरातनीं यान्त्रिकद्विचक्रिकाम् आरुह्य तदीयं विपणौ गमनं, परिचितैः मित्रैश्च सह तदीयं सहजसम्भाषणं न कथञ्चिदपि लोकैः विस्मर्तुं शक्यते। वारचतुष्कं मुख्यमन्त्रिरूपेण तेन प्रगतिशीलाभ्युन्नतराज्यत्वेन गोवाप्रतिष्ठा अभिवर्धिता। राष्ट्रिये च स्तरे मनोहर पर्रिकरः तदा महत्त्वपूर्णभूमिकायाम् आविरभवत् यदा हि भारतस्य रक्षामन्त्रिरूपेण तदीयनेतृत्वे भारतीयसैन्यैः 16-2000 वर्षे पाकिस्तानाधिकृते कश्मीरक्षेत्रे अवस्थितेषु आतङ्क्यास्थानकेषु लक्ष्यभेद्याक्रमणं विधाय तानि विध्वंसितानि। 100% परफेक्ट सर्जिकल स्ट्राइक, मुझे लगता है बहुत कम समय पूरे दुनिया ने देखा होगा। वस्तुतः कर्करोगेण तदीयं वपुः अतिशय क्षीणतां नीतमासीत्, तथापि तदीयः दुर्धररोगोऽयं तदीयाम् अदम्याम् इच्छाशक्तिं न कथञ्चिदपि व्यवच्छेत्तुमक्षमत। अचिरमेव च मार्च मासिके 17 अहनि मृत्युना आलिङ्गनं यावत् असौ अनारतं कार्यमग्नः अवर्तत। तम् अभिवन्दितुं च नूनम् एक एव वचः सर्वथा उपयुक्तः, मृत्युञ्जयी मनोहरः पर्रिकरः। हॉस्पिटल में एडमिट हुए नहीं कि बिल का मीटर चालू, ये मीटर तेजी से आपकी सारी सेविंग्स खत्म कर देगा। तो आज ही policybazaar.com पे जाओ, 5 लाख का हेल्थ इंश्योरेंस लो सिर्फ 500 रुपए महीने। तो भाई सरकार ने विकास की 5 नई योजनाएं लागू की। यार ये सरकार हमारे लिए विकास का कार्यक्रम बनाती कैसे? NSSO है ना, ये सरकार को इतनी जानकारी कहाँ से मिलती है? अरे NSSO है ना। NSSO? ये NSSO क्या है? NSSO यानी नेशनल सैंपल सर्वे ऑफिस, जिसका काम है जानकारियां और आंकड़े इकट्ठा करना, जिसके आधार पर सरकार हमारे विकास की योजनाएं और कार्यक्रम बनाती है। NSSO है ना। निभाएं अपनी जिम्मेदारी, NSSO को दें आंकड़ों की सही जानकारी। जब मन में हो विश्वास तो मेरे जवान और किसान दोनों होंगे कामयाब। जॉन डियर, टेक्नोलॉजी का वरदान, नए भारत की शान। पक्की होगी बुनियादे तो हंसे हिंदुस्तान होगा। पहल करो, शुरुआत करो, करो तो बच्चे बात करो, पहल करो, शुरुआत करो, करो तो बच्चे। वंडर सीमेंट, एक परफेक्ट शुरुआत। लाइफ की कोई गारंटी नहीं, इसलिए policybazaar.com से 1 करोड़ का टर्म लाइफ इंश्योरेंस करवा लो सिर्फ 490 रुपए महीने में, वरना आत्मा को शांति नहीं मिलेगी। यार
रिचे लोकनेता मनोहर पर्रिकर भारतीय लोक संस्कृतो एव सर्वात्मना रमते स्म। सुनील, लोक संस्कृतिश्च प्रकर्षेण प्रतिबिंबते भारतीय ग्रामेषु, ग्रामाणां निराडंबरं सौहार्दपूर्णं संस्कृति समुलसितञ्च जीवनं मोहयति संस्कृत जगतः प्रतिष्ठितं कवि वरमेकम्। प्रिय दर्शकाः, एषः च अस्ति ग्राम संस्कृत्या लालितः, तया च मोहितः कवि यो लिखति हरितमे मनो मधुपगुञ्जनं कलिका नामुल्लासः प्रवहति त्रिविध समीरः परितः प्रसरति सरससुवासः। अहो मधुरा शब्दमाधुरी, उत्सुकास्मि कविवरं मेलितुम्। ऋचे आमन्त्रितोऽस्ति अत्रैव संस्कृत हिंदी विद्वान् एषः डॉक्टर देवी सहाय पाण्डेयः। मान्यमहोदय, स्वागतं भवतः अस्मिन् वार्तावली कार्यक्रमे। भूरिशः धन्यवादः। मान्यमहोदय, एवं तु वेदाः विश्ववाङ्मयस्य अमूल्य निधयो वर्तन्ते। भारतीयसंस्कृतेश्च मूलत्वेन वेदाः सन्ति। अत्र भवद्भिः या वैदिकव्याख्या विहिता, या वेदमन्त्राणां भाष्यं विहितं, तस्य यत् पद्यानुरूपान्तरणं कृतं, तत्र अस्माकं संस्कृतेः का विशेषता च भवद्भिः तत्र प्रतिपादिता अस्ति? वयं जानीमः वेदोऽखिलो धर्ममूलम्। एवं सर्वेषां विचाराणां मूलं वेदे। एवम् एवं, किन्तु दुर्हुता वशात् एवं जनाः वञ्चिताः सन्ति। अस्मिन् विषये मया प्रयासः कृतः यत् सरलतरः सुबोधः सुगम्यः पद्धतिः प्रयोक्तव्या। एवं तु वेदानां मन्त्राणां पद्यगद्यरूपान्तरं मया कृतम्। एवम् एकद्वय त्रीणि उदाहरणम् एवं प्रस्तुतम्। एवं यथा विश्वानि देव सवितरु दुरितानि परासु यद् भद्रं तन्नाशु, पाप दोष सारे के सारे एवं हे सविता देवता हमारे कृपया शीघ्र हरो, किंतु कृत जो मंगलकारी जिनमें हित योजना हमारी एवं प्रेरित उन्हें करो एवं मंगल भूरि भरो। सत्यम विश्वानि देव सवितुर हाँ सवितुर दुतानि पर आशु यद भद्रम तन्ने आशु। अस्तु अपरम किंचित एक मंत्र प्रस्तूयते, भद्रम कर्णे श्रीरामदेव भद्रम पश्येमाचिता इस रंग तुष्टवंशस्तनु विषेम देवहितं विदायु। एवं एवं, तो देवगण कृपा वारि वर्षाओ एवं मुझे इस भांति समर्थ बनाओ। एवं एवं, हमारे श्रवण सुने शुभ बात नैन का शुभ दर्शन से नाथ सत्यम दोष दर्शन से उन्हें बचाओ एवं देवगण कृपा बारी बरसाओ एवं हमें इस भांति समर्थ बनाओ। स्वस्थ हो वंग स्वस्थ हो देह एवं पुष्ट हो वंग एवं शक्ति संपन्न बने प्रत्यंग एवं देव आराधन में संलग्न एवं आयु पूरी 100 वर्ष दिलाओ देवगण कृपा बारी बरसाओ एवं मुझे सब भांति समर्थ बनाओ। मान्य महोदय, एवं तु जनैः इदम् आमान्यते यत् वेदेषु आध्यात्मिकता धार्मिकता ईशभक्ति चेत्यादि विषयाः एव वर्णिताः सन्ति। अत्र ऐहिक नास्ति अपि तु आमुष्मिकम् एव तत्र अस्ति, परं सूत्ररूपेण तत्र वैज्ञानिकविषयाः अपि गुम्फिताः सन्ति। तद्विषये भवतः किम् अभिमतं? सर्वे विषयाः वेदेषु समन्विताः। एवम् एवं, वेदेषु भौतिकजीवनस्य लौकिकजीवनस्य पारमार्थिकजीवनस्य समन्वयं वर्तते। वेदेषु न केवलम् आध्यात्मिकी भावना एवं न केवलं भौतिकी भावना एवं अपि तु वैज्ञानिकभावना अपि वर्तते। एवम् एवं, वेदेषु शल्यक्रियायाः एवं आधिक्यं वर्तते
तस्य सौष्ठवं दृश्यते। विश्वला नाम एका राजन्या आसीत्, युद्धे तस्य चरणाः कर्ता, तस्याः सर्जरी एवं शल्यकृत चिकित्सा कृता। शल्य चिकित्सया स्वस्थीकृता सा एवं अन्ये दिवसे एव युद्धे अकमत्। एवं एवं प्रकरणमस्ति, एवं एव द्रष्टव्यं। तदा तत्काले नार्याः अपि युद्धस्य नेतृत्वं कुर्वन्ति स्म। एवं तथैव एवं विधं परिष्कृतं विकसितं शल्यक्रिया आसीत् यत् एकदिवसानन्तरम् अपि सावीरवाला युद्धक्षेत्रे ज्ञातुं समर्था भूता। वयं ज्ञातुमिच्छामो यत् भवदीया का सर्वश्रेष्ठा संस्कृतरचना भवदीय अभिमते वर्तते, कथं च वर्तते इति। मम रचनायाः प्रौढत्वम् आजादचरितं महाकाव्ये प्रस्फुटितम्। एवं काव्ये काव्यमिदं क्रान्तिवीरचन्द्रशेखराजादस्य वीरचरितम् आश्रित्य लिखितम्। एवम् एकादश सर्गात्मकं काव्येस्मिन् स्थाने स्थाने वीरवरस्य चन्द्रशेखरस्य शब्दचित्रमपि अस्तु लिखितम्। अस्मिन्नेव काव्ये तन्नृपाणां चित्रमपि प्रस्तुतम्। एवं ये आकण्ठविलासमग्नाः आसन् तेषाम् एकं चित्रं हस्तेषु हाला, नयनेषु बाला, कर्णेषु ताला, श्रुतिरूपशाला, कण्ठे प्रबाला, मणिमञ्जुमाला, शाला विशाला, मुदिता नृपाला। अस्माभिः दृष्टं यत् भवद्भिः बिहारी कवेः शतशयी काव्यं संस्कृतेन अनुदितं, तदपि अतीव सरसभाषया, सुगमभाषया, सुबोधभाषया। तद्विषये वयं ज्ञातुम् इच्छामः, तत्र किमस्ति वैशिष्ट्यं। मेरी भवबाधा हरो राधा नागरी सोय, या तनकी झाई परे श्याम हरित दुति होय। एवं तो दक्षा राधा हरतु सैव मे भवबाधा विस्तारम्, एवं आभा यस्या हरितं कुरुते श्यामद्वति प्रसारम्। एवं बिहारी सत्यया दोहा छंदसी एव भवद्भिः अनुदितम्। पश्यत शीश मुकुट कटिकाच्छनी कर मुरली उरमाल, यही बानिक मोह मन बसा बसौ सदा बिहारी लाल। दुभाल किरीटः कटपट पीतः कर मुरली हृदहारः, एतादृशः सुबेशः मे हृदि निवसतु नन्दकुमारः। एवम् अस्तु आचार्य, अस्माभिः सह वार्तालापाय, अत्र साक्षात्काराय धन्यवादः, सभाजयामः भवन्तं। पुनरपि सधन्यवादः। बहुशः धन्यवादः, साधुवादः, शुभाशयः। एवम् अस्तु, नमो नमः। प्रतिपादयति वार्तावली यद् अस्माकीना संस्कृतभाषेयम् आबालवृद्धैः सर्वैरेव अधीतव्या। तदर्थं च अत्रैव नित्यशः प्रयत्यते अस्माभिः संस्कृतशिक्षणमाध्यमेन। तर्हि जानीमः किमस्ति अद्य शिक्षणस्य विषयवस्तुः। नमस्कारः। पूर्वकक्षासु वयं वाक्यानाम् अभ्यासं कृतवन्तः, अद्य पुनः संस्कृतवाक्यानाम् अभ्यासं करिष्यामः। भवन्तः जानन्ति न वा यत् भारतदेशे षट् ऋतवः भवन्ति। कति ऋतवः भवन्ति? षट् ऋतवः। वसन्त, ग्रीष्म, वर्षा, शरद्, शिशिर, हेमन्त, षट् ऋतवः। वसन्तागमे तत्र पुष्पेषु वर्णाः भवन्ति, पीतवर्णः, श्वेतवर्णः, रक्तवर्णः, पत्राणि भवन्ति हरितवर्णानि पत्राणि। तु भवन्तः द्रष्टुम् इच्छन्ति? इच्छन्ति? अधुना उद्याने चलामः, चलो सज्जा भवन्तु, चलतु आगच्छतु। अधुना वयम् उद्याने स्मः। अस्मिन् उद्याने
वसंत आगमे अत्र पुष्पाणि विकसन्ति अधुना एतत् रक्तवर्णं पुष्पं केसरवर्ण केसरवर्ण पुष्पं एतत् पत्रं हरितवर्णं एतदपि पुष्पं श्वेतवर्ण पुष्पं श्वेतवर्ण एतानि हरितानि तृणानि एतानि हरितानि तृणानि एतेषु अपि पश्यन्तु तत्र पुष्पाणि सन्ति पीतवर्णानि एषः वृक्षः तत्र चम्पा इति भवति चम्पापुष्पस्य वृक्षः वर्तते एतानि पुष्पाणि पुष्पाणाम् अत्र पादपानि पादपाः सन्ति पुष्पाणां पादपाः सन्ति अस्मिन् उद्याने वसन्तागमे सर्वाणि तृणानि सर्वेपि वृक्षाः तत्र अधुना नूतनानि जातानि नूतना सर्वे जाता वसन्तागमे तत्र प्रकृतोः सर्वमपि नवीनं भवति यथा प्रकृतौ नवीनता आयाति तथैव जीवानां मनसु अपि नवीनता आयाति एषा वसन्त ऋतुः कः ऋतुः सर्वेषां मनसु नवीनः नवीनः उत्साहः जायते तु अधुना प्रकृतौ नवीनता वर्तते तु वयं सर्वेपि एकं गीतं गायामः सम्यक् सुरवीर्वहति वसन्तागमे प्रकृति हृष्यति वसन्तागमे लोका हृष्टा भवति प्रसन्नः शिशिरो यात्या याति वसन्तः सुखं वर्धते वसन्तागमे सुरवीर्वहति वसन्तागमे प्रकृति हृष्यति वसन्तागमे प्रेम वर्धते वसन्तागमे अस्तु शोभनम् सम्पन्ना इयं कक्षा आगामिसप्ताहे संस्कृतकक्षायां वयं पुनः मेलिष्यामः तावत्पर्यन्तं नमस्कारः हॉस्पिटल में एडमिट हुए नहीं कि बिल का मीटर चालू ये मीटर तेजी से आपकी सारी सेविंग्स खत्म कर देगा तो आज ही policybazaar.com पे जाओ 5 लाख का हेल्थ इंश्योरेंस लो सिर्फ 500 रुपए महीने में बंधन की ताकत से गौरव की पहचान है हम शुद्धता के वादे से हर कदम साथ है हम वाइजैक स्टील जय जय गंगे जय जय गंगे नमामि गंगे नहीं रुकेंगे हम स्वच्छ करेंगे तू युग युग से बहती आई तूने ही हमको पाला है तेरी उंगली पकड़ चलना सीखा जीवन तूने ही संभाला कर्ज चुकाना है हमको कर्तव्य निभाना है हमको नमामि गंगे स्वच्छ करेंगे हम स्वच्छ करेंगे मेरे बाद फैमिली का ध्यान कौन रखेगा इसका बाप Yes. क्योंकि मैंने लिया था 1 करोड़ का टर्म लाइफ इंश्योरेंस बस 490 रुपए महीने में policybazaar.com पे ऋचे प्रकृति ही हृष्यति वसंतागमे प्रिय दर्शकाः सुखं वर्धते वसंतागमे सुनील मोदो वर्धिष्यते निर्णयागमे स्पर्धा निर्णयः अद्य घोषणीयः ऋचे स्मराम्यहम् गीतानुवाद स्पर्धायाः निर्णयः अद्य च स्पर्धायाम् अस्यां विजयी वर्तते अभिनवः एकः स्पर्धकः वाराणसीयः 15 वर्षदेशीयः आलोककुमारः उत्तमं शोभनम् इदं चास्ति अमुना अनुदितं विजयी स्पर्धागीतम् भक्ति दोलयन्ति निशेयं सुरम्या भक्ति दोलयन्ति निशेयं सुरम्या प्रियमन्दमुदिरय भूयः तां ह्यस्त्यां रसिनीं कथां हि भक्ति दोलयन्ति निशेयं सुरम्या
त्वह्यां भ्रमेकं पत लज्जय शिरसाञ्चलु सर्पत् रात्रिरिवं मायां व्यथत अन्यो हि प्राप्तः प्रत्युषवर्णः भक्ति दोलयन्ति निशेयं सुरम्या प्रियमन्दमुदीरय भूयः तां हस्त्यां रसिनीं कथां हि भक्ति दोलयन्ति निशेयं सुरम्या पश्यामग्निवाहं वैभावयन्ति एकं स्वप्नम् ईषत् प्रबुद्धि वा ईषत् सुप्ति वा भक्ति दोलयन्ति निशेयं सुरम्या प्रियमन्दमुदीरय भूयः तां हस्त्यां रसिनीं कथां हि भूयो भूयः अभिनन्दनमस्तु आलोक महोदय। अस्य च गायिका सरिता भावे महोदया अपि अभिनन्द्यते अस्माभिः। प्रियदर्शकाः, साम्प्रतञ्च गीतानुवादस्पर्धायाम् अस्माभिः नूतनं किमपि सङ्कल्प्यते, भारतस्य प्रादेशिकभाषाणां लोकप्रियगीतानां संस्कृतानुवादः। हळवे हळवे हालो रे कोरी तारा पावलिया तळवाशे पावलिया तळवाशे पछी पीड़ा ना सेवाशे रे गोरी हळवे हळवे हालो रे कोरी तारा पावलिया तळवाशे। अस्य च संस्कृतानुवादः भवद्भिः यथा पूर्वं वार्तावल्यः नियमानुरूपं एप्रिल मासे प्रथमदिनं यावत् अस्मभ्यं प्रेषणीयः। स्पर्धा निर्णयश्च तत्पश्चात् एप्रिल मासिके षष्ठे दिने श्रावयिष्यते। मान्याः, पुनरेकदा सज्जीभवन्तु गीतानुवाद कार्यार्थं, सममेव च वार्तावली विषये स्वकीय प्रतिक्रिया प्रतिस्पन्द प्रेषणार्थं। प्रियदर्शकाः, आधुनिक युगानुरूपं किल अस्मदीयानि ट्विटर यूट्यूब फेसबुक सञ्जालानि अनुदिनम् आपूर्यन्ते विपुल मात्रिकैः भवदीय प्रतिस्पन्दनैः। तच्च सर्वम् अस्मत्कृते सिद्ध्यति सर्वदैव प्रोत्साहकं प्रेरणाप्रदम्। प्रेरणा स्रोतश्चैतत् अविरतं प्रवर्तेत। वसन्तागमः स्फूर्तिप्रदो भवतु सर्वेभ्यः। भारतीय नववर्षागमश्च सर्वेभ्यः मांगल्यं मावहतु। नमो नमः। शिवनाडर विद्यालये संस्कृत कक्षायां वयं वार्तावलीं पश्यामः। एषः ज्ञानप्रदः कार्यक्रमः अस्ति। वार्तावल्यां याः प्रवाही वार्ताः भवन्ति ताः रुचिकराः भवन्ति। एताभिः वयं देशविदेशस्य विभिन्नाः सूचनाः प्राप्नुमः। वार्तावल्याम् आरम्भे यानि सुभाषितानि भवन्ति तानि मह्यं प्रेरणाम् ऊर्जां ददाति। यथा विक्रमार्जितसत्त्वस्य स्वयमेव मृगेन्द्रता, गुणाः पूजास्थानं गुणीषु, न च लिङ्गं न च वयः इत्यादीनि। वार्तावल्यः त्रिज्याखण्डे ये संवादाः भवन्ति ते मह्यं रोचन्ते। यथा बिबेक देबरॉय महाभागानां, मंजुल भार्गव महाभागानां च संवादः। वार्तावल्याः व्यासखण्डे यत् खेलक्रमे संस्कृतशिक्षणं भवति तत् अत्यधिकं ज्ञानप्रदं भवति। संस्कृतव्याकरणस्य अनेके सिद्धान्ताः यथा कारकाणि, उच्चारणस्थानानि वयम् अनेन ज्ञातवन्तः। वार्तावल्याः माध्यमेन अस्माकं संस्कृतभाषायाः ज्ञानं वर्धितम्। यथा अनया अहं विभिन्नान् नूतनान् संस्कृतशब्दान् जानामि। पुनश्च अनया संस्कृतसम्भाषणस्य अभ्यासः अपि भवति। वार्तावल्या अन्ते यानि अनूदितानि गीतानि भवन्ति तानि मह्यं रोचन्ते।